किंचित ओम प्रियं ब्रह्मा वरुणेन्द्र रुद्रमरुतः दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थिततदेन मनसा पश्यन्ति यं योगिनः यस्यान्तं न विदुसुरासुरगणा देवाय तस्मै नमः। पृष्ठे भ्राम्यदमन्दमन्दरगिरे ग्रावाग्रमण्डूयनाथ निद्रालोः कमठाकृतेर्भगवतः श्वासानिलाः पान्तु वः यत्संस्कारकलानुवर्तनवशात् बेलानिभेनम्भसां यातायातमतन्द्रितं जलनिधेर्नाद्यापि विश्राम्यति। ये अकारादीनां वर्णानाम् अभिधानानि वैष्णवरीत्या रौद्ररीत्या और शाक्त अर्थात रीत्या अनुद्य अन्योन्य सांकर्यम माभूति रौद्रान रुद्रैस्तथा शाक्तान भारत्यंशैः उद्धरेत् यद्यपि व्यापका मंत्रा नित्यं सिद्धा महामुने स्युः शक्तिशालिनो मंत्रा एवं सृष्टि विचिन्तनात्। अर्थात यत् रौद्रे रौद्रपर्यायाः शाक्तै शाक्तपर्यायाः और भारत्यंशे वैष्णव संदर्भे वैष्णवपर्यायः स्यात्। उज्झितोक्तक्रमं यो हि मंदात्मा मंत्रमुद्धरेत्। उक्तक्रमम् उज्झित्वा अर्थात यदि कदाचित् वैष्णव संदर्भे रौद्रपर्यायाः नियुज्यन्ते रौद्र संदर्भे सारस्वत पर्यायाः नियुज्यन्ते वाण्याः वाग्देवतायाः तो तत्र किं भवति भवन्ति शापदा मंत्राः शपन्ति शास्त्रातिवर्तिनः तस्य शास्त्रं मर्यादां ये अतिवर्तन्ते उल्लङ्घिनः मंत्राः शापप्रदा भवन्ति शापाय भवन्ति। उल्लङ्घने अनुल्लङ्घने अभ्युदयः किन्तु एनं वर्तमानम् अनुसर्तॄणां सिद्धिः प्राप्यते सिद्धिर्भवति अनुजित्वा क्रमं सर्वं यः सुधीरमन्त्रमुद्धरेत् तस्याध्ययनमात्रेण मन्त्रः सिद्धिं प्रयच्छति। एवं क्रमम् अपरित्यज्य अर्थात यथोक्तं क्रमम् अनुसरन् मंत्राणाम् उद्धारः क्रियते उद्धाराणाम् अनुष्ठानादिकं क्रियते तस्य अध्ययनमात्रेण मन्त्रः सिद्धिं प्रयच्छति। जपः अपि अध्ययनमेव तावत्। स्वाध्यायः यद्भवति पातञ्जलानां मुखे गायत्र्यादीनां पवित्राणां मन्त्राणां स्वप्रणवादीनां पवित्राणां मन्त्राणां जपः स्वाध्याय इति परिभाषितं योगशास्त्रेषु। तस्य अध्ययनमात्रेण मंत्राः सिद्धिं प्रयच्छति। ध्यातं सकृत भवानेककोट्यौघं हरत्यरं हरतियलं सुदर्शनस्य तद्दिव्यं भर्गो देवस्य धीमहि। अत्र गायत्र्यर्थं पुरस्कृत्य देवस्य भर्गः धीमहि। तो मन्ये अहिर्वन्यः अग्रे वक्ष्यति नारदेन भगवता न पृष्टः एतावता किमपि ये कस्यचित् प्रक्षिप्तम् इति प्रतीयते। एकवारं ध्यातम् अनेक कोटि अघौघं यः हरति अरम् अलम कोट्यौघं हरति यः सुदर्शनः तस्य दिव्यं भर्गः टु भ्रजस्क पाके इत्यस्मात् अविद्या तत्कार्ययोः वर्जनात् भर्गः तं देवस्य भर्गः। अत्र देवस्य भर्गः देव एव भर्गः इति अस्माकं स्वीक्रियते। देवस्य भर्गः नाम देव एव राहुः शिरः इत्यादिवत् औपचारिकी षष्ठी वर्तते। देवस्य भर्गः धीमहि ध्यायेम बहुवचनं शिष्यादिव्यपेक्षया। अहिर्भृत्योवाच किं समुद्धरे पूर्वम् अग्निशोमात्मना स्थितां विष्णुस्थां परमात्मस्थां स्पृशन्तीं व्यापिनीं पुनः वाणी हृदयमादाय योजयेदन्तरात्मना हृदा पुनः समायोज्य योजयेदूष्मणो द्वयं पंचबिन्दुं महाशक्तिं
स्मरेदथ तदासनं व्योमेशम् आश्रयन्तीं तां स्मरेदथ धिया पुनः। शक्तिमन्त्रोद्धारः कथं भवति? पूर्वम् अग्निशोमात्मना स्थितम्। अस्य हिन्द्यां व्याख्या पठ्यताम्, अनुवादं पठ्यताम्। साधक सर्वप्रथम अग्नि र और सोमात्मक स रूप से स्थित होने वाली शक्ति का उद्धार करे, जो विष्णु में तथा परम आत्मा में स्थित है, पुनः जो सर्वथा स्पर्श करने वाली है तथा सर्वत्र व्याप्त रहने वाली है। साधक बोली जाने वाली अपनी वाणी को हृदय में सोचकर उसे अंतरात्मा से युक्त करे, फिर उसे हृदय से युक्त कर दोनों ऊष्मा से संयुक्त करे। इसके बाद उसकी आसन भूता पंचबिंदु ईकार रूप माया का स्मरण करे। पुनः व्योमेश ओंकार का आश्रय लेटी हुई ओम ईम उसका बुद्धि से स्मरण करे। व्योमेशम् आश्रयन्तीं तां स्मरेद अथ धिया पुनः। अग्निशोम इति अस्य अर्थः किं कृतं? रकारः शकारः वा? शकार रकारः? स रकार अग्निः सोमः शकारः, अग्निः रकारः। तत्र वाणी हृदयम् ईकारः, अंतरात्मना हृदा पुनः समायुज्य तत्र ऊष्मणोद्वयम् उपरि अनुस्वारः एवं पंचबिन्दुं महाशक्तिं स्मरेद तदासनम्। अत्र केवलम् ईंकार एव अस्य उद्धारः भवति, पंचबिन्दु तु ईकारः भवति। पंचबिन्दु ईकारः तस्मिन् अनुस्वारे दत्ते सति शक्तिबीजं भवति। संक्षेपतस्तत्प्रभावः। इयं दिव्या महाशक्तिः सोमसूर्याग्निभूषणा माया नाम तनुर्विष्णोः ऐश्वर्यदा उज्ज्वला। स्थूल सूक्ष्म परत्वेन शक्तिरेषा निदर्शिता सौदर्शनानां मंत्राणाम् इयं योनिर्महामुने। इयं दिव्या महाशक्तिः सोमसूर्याग्निभूषणा, सोमसूर्याग्नि विभूषिता या दिव्या शक्तिः माया नाम तनुर्विष्णुः। तत्र ईंकार एव तावत् अत्र वर्तते, ईकारः पंचबिन्दु इति ईकारे एव भवति। माया नाम तनुर्विष्णोः ऐश्वर्यदा उज्ज्वला। स्थूल सूक्ष्म परत्वेन शक्तिरेषा निदर्शिता। एषा शक्तिः द्विविधा निदर्शिता, स्थूला सूक्ष्मा परा च। सौदर्शनानां मंत्राणाम् इयं योनिर्महामुने। सुदर्शनात् भगवतः विष्णोः संकल्पात् ये केचन मंत्रा विनिसृताः, सर्वेषामपि योनिः इयम् एव। विष्णु संकल्प रूपाणां ये चान्ये वैष्णवा भुवि, इयं सा परमा शक्तिरहंतेयं हरेः परा। ये ध्रुवम् आत्मास्ति राधिका इति श्रीमद्भागवते 12 स्कंदे वर्तते। सा परमा शक्तिः आत्मशक्तिः हरेः परा आत्मशक्तिः इयम् एव। अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां, जीवभूतां महाबाहो ययेदं धार्यते जगत्। अपरेयमितस्त्वन्यं भूमिरापो नलो वायु खं गीतासु वर्तते। भूमिरापो नलो वायु खं बुद्धिरेव च अहंकार इति यं मे भिन्ना प्रकृतिरष्टधा। भिन्ना प्रकृतिरष्टधा अपरेयमितस्त्वन्य एतावता अपरा शक्ति प्रकृतिं विद्धि मे पराम्। अत्र परा हरेः पराशक्तिः अहंता इयं वर्तते। विचित्र अनेक शब्दार्थ तत्तत् संकल्प कोरका कदम्बाकार कदम्ब कोरकः कलिका इतिवत् इति यावत् कोरकः सर्वेषाम् अर्थानां शब्दानां तत्तत् संकल्प रूप कोरकः अस्मिन् शब्दार्थयोः अविनाभाव भूता दशायां शब्दार्थयोः अस्मिन् दशाया विगृहीता भवन्ति अस्मिन् कोरके। युगमान्तैरादिभिः षड्भिः आद्यन्तस्वर षड्गयोः अंगकृप्तिः समुद्दिष्टा शक्त्या मेलितया
स्वया युग्मान्तैरादिभिः युग्मान्तैः युग्मान्तैः आदिभिः युग्मान्तैः, यही सुदर्शन की शक्तिभूता दशाक्षरी महाविद्या है जो स्थूल परा तथा सूक्ष्म परा आकार वाली और विष्णु संकल्प रूपिणी है। यह तत्त विचित्र संकल्पों के सद्भावों तथा असद्भावों की जन्मदात्री है। विष्णु की यह सर्वश्रेष्ठ सुदर्शन चक्र में रहने वाली स्थिति सभी पदार्थों में अनुस्यूत है। आकाश से लेकर पृथ्वी पर्यंत जितने भी ऐश्वर्यों के भेद हैं उनमें रहने वाली है। तस्य अनुवादः पठ्यते भवता? सप्त आकाशे तु 15 वर्तते, इदानीम् अष्टमः। मनसाभ्यस्यतां शक्तिं सन्तोषावधि वैष्णवीं समुद्धरेण महामन्त्रं सौदर्शनम् अनन्यधीः। तां शक्तिम् उपरि प्रोक्तां शक्तिं सन्तोषावधिं यावदलं बुद्धिर्भवति तां वैष्णवीं शक्तिं मनसा अभ्यस्य। तो ये एकः लक्ष्मी तापिनी उपनिषद् इति वर्तते। लक्ष्मी तंत्रे अस्य उल्लेखः वर्तते। तत्र मनसा अभ्यस्य नाम नादश्रवणेन नादानुसन्धानेन तां शक्तिं सन्तोषावधि वैष्णवीं, यावत् सन्तोषः नाम यावत् सर्वं प्रपञ्चस्य विलयः यावत् भवति तावत् तस्याः मनसाभ्यासः करणीयः। तदनन्तरं समुद्धरेण महामन्त्रं सौदर्शनम् अनन्यधीः एकाग्रचित्तेन सौदर्शनं मंत्रं समुद्धरेत्। अमृतं शक्तिहृदभूतम् अप्रमेयेन वर्णयेत्। शक्तिहृदयभूतम् अमृतम् अप्रमेयेन अकारेण अप्रमेयेन वर्णयेत्। दिव्यं तदन्तरात्मानं परमात्मानं अंजसा योजयेत् प्रथमेनैव तस्तां तृप्तिं तु केवलं तत्सितं सोमं तत्सितं च स्मरेद बुधिः सुधीः अशेष भुवनाधारं तत्स्तमानन्दमेव च। ये अनंत बीजं मन्ये अत्र अस्मिन् उद्धृतम् अस्ति। अनुवादे किं वर्तते? दशाक्षर सोचने शक्ति के हृदय से उत्पन्न अमृत को अप्रमेय से कल्पित करे। तदनंतर दिव्य आत्मस्वरूप परमात्मा हकार को अंजस प्रथम से युक्त करे। फिर उसमें रहने वाली केवल तृप्ति तथा उसमें रहने वाले सोम का सुधी साधक स्मरण करे। फिर प्रणवम् उच्चार्य और हृल्लेखा उच्चार्य यद्वा हृल्लेखाम् उच्चार्य तदनन्तरं सकारः हकारः स्राकारः रकारः ओंकारः फट्कारः स्वाहान्तम् एवं दशाक्षर मंत्रोद्धारः। अन्यः कश्चित् मन्त्रः वा? अत्र समापने किञ्चित् विमर्शनम् अपि दत्तं। चतुरक्षरी कूट सह सह त्र्यक्षरकूट स्रा स्रा। दशाक्षरी महाविद्या इस इस र आ र अ सहस्रार। इस प्लस व्यंजन स्वर भिन्न भिन्नेन सहस्रार दशाक्षरी महाविद्या आगता। तो मुख्यतस्तु अस्य प्रणवपूर्वकं सहस्रार हुंफट् इत्येव मंत्रार्थः सहस्रारम्। एकः अमामिमि मोम इति सर्वान् स्वरान् उच्चार्य हेतिराज तदनन्तरं सहस्रार हुंफट् इत्यपि वर्तते। कालपावकमादाय दुष्टपापेन्धनालनं योजयेत् व्यापकेनैव नाना विधविभाविना। केवलं तत्सितं सोमं तत्संस्थितं स्मरेत सुधीः अशेष भुवनाधारं आनंदमेव च। तत्स्थानं कालपावकमादाय
कालपावकः कालाग्निरुद्रः दुष्टपापेन्धनालनं दुष्टपापानाम् इंधन पापरूप इंधनस्य कृते यत् अनलं भवति कालपावकं योजयेत् व्यापकेन योजयेत् नानाविधविभाविना। अत्र रकार क्षकार इत्यादीनाम् अपि अत्र उद्धारः शक्यते। एतत् गुरुमुखागमात् अस्य उद्धारः यथा तत्र स्वातन्त्र्येण न करणीयः। अक्षरी महाविद्या शक्तिः सौदर्शिनी त्वयं स्थूल सूक्ष्म पराकारा विष्णु संकल्प रूपिणी तत्तद् विचित्र संकल्प सदसत् भाव भाविनी सर्वभावानुगा विष्णु परा सौदर्शिनी स्थितिः आकाशादि पृथिव्यन्त भूति भेदानुयायिनी सूक्ष्म सौदर्शिनी शक्तिः कारणादि विभागिनी। स्थूल सूक्ष्म पर इति भेदा यत् प्रोक्तं तत् कथं भवति? सर्वभावानुगा विष्णोः परा सौदर्शिनी स्थितिः, सर्वव्यापकः पृथिव्यादिषु यत् सर्वव्यापकत्वेन या स्थिता सा परा, या कारणादि विभाविनी सा सूक्ष्मा, और या स्थूला तत्तद दुरित दैत्यौघ तमो विध्वंसनात्मिका स्थूल यत् सुदर्शनस्य येतिराजस्य एतेषां दुरित दैत्य दुरित रूप दैत्यं दुरितश्च दैत्यं च दुरितं भवति पाप्मनां दैत्यानां समूहानां यत् तमः वर्तते तस्य विध्वंसनात्मकः यः सुदर्शन स्थूल रूपं भवति सांकल्पिक स्थिति तस्य भवति स्थूलत्वं। विपरीतक्रमेण सर्वभावानुगा परा आकाशादि पृथिव्यंत भेदानुयायिनी सूक्ष्मा और स्थूला दुरित दैत्यादि अघ येषां समूह रूप अघस्य विध्वंसनात्मिका स्थूला। एवं किं भवति? स्थूल सूक्ष्म पराकारा विष्णु संकल्प रूपिणी तत् अर्थक्रमबलीयान् भवति इति स्थूल सूक्ष्म पराकारा इति आदौ परा परिभाषिता, तदनन्तरं सूक्ष्मा, तदनन्तरं स्थूल। स्वरव्यञ्जनकूटैः कूटस्थैः स्वरव्यञ्जनकूटस्थैः पूर्णेयं चतुरक्षरी निदानं सर्वसिद्धीनाम् अपदं लोभनाशयोः कूटे त्यर्णमये स्वस्या परत प्रायशस्थितेः याभ्यां षडक्षरी शैषा विद्या भुवनकारे। चतुरक्षरी विद्या स ह स्रा र चतुरक्षरी स ह स्रा र हुम फट् सहस्रार हुम फट् इति षडाक्षरी ओंकार पूर्वकं षडाक्षरी कूटे त्यर्णमयी तस्या परत प्रायशस्थिते याभ्यां षडक्षरी सैषा विद्या भुवनकारिका भुवनस्य जननी इति यावत्। इदानीं त्रेधा पंचमबीज कथनं परमात्मानमादाय योजयेदुदयेन तु प्रधानं संस्पृशेत् भूयः परं बीजं तु पंचमम्। परमात्मानमादाय योजयेदुदयेन तु अस्य किञ्चित् हिंदी पठ्यते, हिन्द्याम् अस्य अनुवादः पठ्यते। अब 3 प्रकार से होने वाले पंचम बीज को कहते हैं। परमात्मा को लेकर उदय से युक्त करे, फिर प्रधान को स्पर्श करे हुम, यह सर्वश्रेष्ठ पंचम बीज है। तो चतुरक्षरिया परमात्मा उदय उ इटिस्म, फिर प्रधान का स्पर्श करे हुम, यह सर्वश्रेष्ठ पंचम बीज कहा गया। तो पंचमा स ह स्रा र हुम इति आदाय पंचमः सूर्यमुद्दामकालाढ्यं सूक्ष्मं तद्बीजमुच्यते सप्राणं भवनाधारं रक्षो दुरितमर्दनम्। इदानीमस्य पंचमबीजस्य महिमा उच्यते। सूर्यम् उद्दामकालाढ्यम् कालेन आढ्यं सूर्यं तस्य सूक्ष्मं तद्बीजम् उच्यते
सप्राणं प्राणेन युक्तः भुवनाधारं भुवनस्य आधारः रक्षोदुरितमर्दनं राक्षसानां पाप्मनां निवारकः अयं पंचमः बीजः। स्थूलं तु पंचमं बीजं सौदर्शनमनुत्तमं। पंचमं बीजं स्थूलं सौदर्शनं भवति। इदानीं षष्ठ बीजं श्रीचरणः सुदर्शन मन्त्रस्य उपदेशोऽपि वर्तते। अच्छा, सुदर्शनस्य सहस्रारोपणमपि अष्टोत्तर शत मन्त्रमपि वर्तते। ओम क्लीं कृष्णाय गोविंदाय गोपीजनवल्लभाय पराय परमपुरुषाय सर्वेषां मंत्राणाम् अस्मिन् अस्माकं क्रमे अन्तर्भावः भवति। अन्तर्भावः पञ्चदशी अष्टाक्षरा सर्वमन्त्राणाम् अस्मिन्नेव अन्तर्भावः भवति। अष्टादशाक्षरमन्त्रस्य अपि अन्तर्भावः दर्शनरीत्या यावत् उपनयन गायत्र्या उपदेशः न भवति तावत् बौद्धरीत्या अस्ति तावत् बौद्धदर्शनस्य अधिकारः। यदानीं गायत्र्या उपदेशः भवति तदनन्तरं वैदिके अधिकारः। यदानीम् उपनयनानन्तरं शैवे अधिकारः, भस्मत्रिपुण्ड्र इत्यादिभिः स्मार्तेषु अधिकारः। तदनन्तरं भवति सौरे अधिकारः। तो सौरः सुदर्शनः अस्माकं क्रमे सौर एव भवति। सूर्यभगवान् एव सुदर्शनः। सूर्यभगवान् एव सुदर्शनः। तदनन्तरं सौरानन्तरं भवति वैष्णवदर्शनं। वैष्णवदर्शने यत्किमपि समाविष्टं तेषां सर्वेषां समाहारः। पश्चात् भवति शाक्तदर्शनं। त्रितारी बाला ललिता सहस्रनाम सौन्दर्यलहरी इत्यादीनां तदनन्तरं सर्वान्तेव एवं सर्वेषामेव दर्शनानाम् अत्र पर्यवसानं भवति। समन्वयश्च जायते, समन्वयः भवति। तत्तत् दर्शन एकदर्शनमात्रम् आदाय यदि तत्रैव पर्यवसिताः तर्हि सम्पूर्णस्य ग्रहणं न भवति। तत्तु अधीतम् अस्माभिः एकस्य एव दर्शनस्य अस्मिन् क्रमे सर्वेषां दर्शनानां नास्तिकदर्शनानामपि समावेशः। किन्तु अन्येषां दर्शने एकैकस्मिन् केवलं यदि केवलं किं नाम केवलं भवतां केवलं वैष्णवं वा स्मार्तं वा शैवं वा एकस्मिन् दर्शने यदि स्थीयते दर्शन एकैकस्य दर्शनस्य यदि क्रियते किं नाम परिशीलनं क्रियते किन्तु तावदैकपर्यवसीयते। किन्तु अस्मिन् सर्वेषामेव तद्भूमिका सर्वदर्शनस्थितयः इति अस्माकं सूत्रेषु शक्तिसूत्रे लिखितम्। भवता यत्किमपि अधिगतम् उपदेशः वैष्णवानां मन्त्राणां, किन्तु अत्र हरिः एकः हरिः भवति, सुहृद उदासीन इत्यादि विचारः करणीयः। यदि भवता सहस्रार जप्यते, सुदर्शन मंत्रं जप्यते तर्हि अघोर मंत्रं न जपनीयम्। अघोरस्य घोरस्य घोरघोरधरस्य च भवतां पाठः कृष्णयजुर्वेदे किं भवति? अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। यदि अघोर मंत्रः जप्यते तो सुदर्शन मंत्रः न जप्यते। उभयोः किञ्चित् किन्तु पूजावसरे शिवाराधनवर्षे शिव पंचायतन पूजावसरे सद्यो जातादि मंत्रपूर्वकमेव
वयं स्मार्ताः स्मार्तेभ्यः स्मार्तेय एव शैव एव शिवस्य शिवस्वरूप एवं वर्तते। यदि भवता अघोरमन्त्रः जप्यते तर्हि सुदर्शनं अघोरमन्त्रस्य सुदर्शनं न जपनीयम्। न जप यदि नृसिंहमन्त्रराजः जप्यते उग्रं वीरं महाविष्णु ज्वलन्तं सदाशिवं, तर्हि त्वरिता नित्यायाः आराधना न क्रियते। येषां यथा जनानामपि भवति अत्र बडगलै तेङ्गलै इत्यादीनां यष्टायष्टिर्लघुला लघुडिर्भवति। तद्वत् मन्त्रदेवतानां मन्त्राणाम् अपि अन्योन्य वैरिभावः वर्तते। तो यदि सुदर्शनं जप्यते तर्हि अघोरः न, यद्वा एकस्मिन् एव समये न जप्यते, एकस्मिन् एकस्मिन् न जप्यते। एवं बहूनां मन्त्राणां न्यून्य बाध्यबाधकत्वं भवति। यस्य आशयः यदि अघोराः, सुदर्शनस्तु तैजसमन्त्रः, तैजसात्मकम्, और ये भवति और अघोरः भवति जलमूर्तिः। अघोरं जलमूर्तिः, जलमूर्तिः भवति अघोरः। यदि उभयोः युगपत् सह एव अनुष्ठानं क्रियते तो कश्चित् विप्लवः नूनं भविष्यति। एवं मन्त्राणामपि तर्हि उच्यते तन्त्रागमेषु स्वयं गृहीतमन्त्रेभ्यः क्लिश्यन्ते अल्पबुद्धयः। यदि स्वयं मन्त्रं गृह्यते पुस्तकादीन् अवलोक्य तेन ये वराकाः ते स्वयं किमपि फलं न भवति, न च काचित् ऐहिकम् अपि न भवति, आमुष्मिकम् अपि न भवति। अच्छा, तो षडक्षरं त्रेधा षष्ठबीजं कथनम्। यत्तत् सांकर्षणं घोरं लाङ्गलं परमायुधं योजयेद प्रमेयेण चन्द्रिका केवलेन च परम तत्परमं षष्ठं दीप्तिशाली सुदर्शने सर्वशास्त्रार्थ कूटस्थम् इति तेजो प्रमेयत षष्ठे पराशक्ति स्थितिर्बीजे सेयं नारद दर्शिता। तत्फुल्लनयनाकारं फुल्लैर्यन्नयनैर्वृतं प्रथितं समाक्रान्तं विश्वाप्यय ऋतुज्वलं सूक्ष्मं षष्ठं समुद्र हिंद्यां पठ्यताम्। यत्तत् संकर्षण। अब 3 प्रकार से होने वाले षष्ठ बीज को कहते हैं। जो संकर्षण का सर्वश्रेष्ठ और महाघोर आयुध लांगल है, उसे अप्रमेय से तथा केवल चंद्रिका से हम युक्त करें तो वह सर्वश्रेष्ठ दीप्तशाली सुदर्शन का षष्ठ बीज बन जाता है। पुनः पठ्यताम्। अब 3 प्रकार से होने वाले षष्ठ बीज को कहते हैं। जो संकर्षण का सर्वश्रेष्ठ और महाघोर आयुध लांगल है, उसे अप्रमेय अ से तथा केवल चंद्रिका से हम युक्त करे तो वह सर्वश्रेष्ठ दीप्तशाली सुदर्शन का षष्ठ बीज बन जाता है। षष्ठ बीजः किम? हम होम पकार पवर्गस्य अच्छा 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 अच्छा, फ्रॉम अति भवति, फ्रॉम चिरीं क्लीं इत्यपि भवति। ये अस्य कश्चित् व्याख्या टीका वा पठ्यते। घोरं लाङ्गलं परमायुधं, तत्र लाङ्गलं किमस्ति?
संकर्षणम आयुध फ फ इति फ प फ फकार फकार ये पवर्गस्य फ्रॉम द्वितीय भवति फ्रॉम फॉर्म हाँ फ्रॉम चिरीं क्लीं एवं एकः सौदर्शनं मंत्रं भवति। अच्छा सर्वशास्त्रार्थकूटस्थम् इति तेजो प्रमेयकं षष्ठे परास्थितिर्बीजे सेयं नारद दर्शितः। फ्रॉम फ्रॉम तत्फुल्लनयनाकारं फुल्लेर्नयनैर्वृतं प्रथितं परमाक्रान्तं विश्वाप्ययकृदुज्जलं सूक्ष्मं षष्ठं समुद्दिश्य दिष्टं बीजं बीजं सौदर्शनं परं यस्मात् नयति सन्मार्गं चित्वागं बाह्यमान्तरम्। तो अनेन षष्ठः बीजः कथितम्। अग्रे पठ्यताम्। प्रतथे च मुहुर्वृद्ध्या विश्वमाप्याययत्यपि इयन्ते मध्यमावस्था सूक्ष्मा षष्ठी प्रदर्शिता इति श्वेताख्या व्यापकाक्रान्ता आह्लादेन तु केवलं षष्ठी स्थूला समुद्दिष्टा त्रिधा नारद ते मुने। अस्य हिन्द्यां पठ्यताम्। श्वेताख्या हे नारद श्वेत कहा जाने वाला व्यापक श्वेत तरफ फ इति कहा जाने वाला व्यापक अ से आक्रांत केवल आह्लाद टिट तथा फट यह सुदर्शन का षष्ठ स्थूल बीज कहा जाता है। इस प्रकार हे मुने श्री नारद षष्ठ बीज को 3 प्रकार से हमने आपसे कहा। अच्छा एक एव त्रिधा समुद्दिष्टा विधानारद त्रिधा नारद ते स्थाणुं छित्त्वा यथा दग्ध्वा पूर्वं केदारकारकः फलप्रापण बीजानि प्रथयित्वा च वारिणा आप्याय्य शान्तसन्तापो व्याप्नुवन् विविधं फलम् आह्लादं लभतेतीव सेयं षष्ठी परामुने इति ते दर्शिता यथा केदारकारकः कर्षणादि कृषिबलाः कर्षणे स्थाणुं छित्त्वा तत्र स्थाणु भवति तस्य छेदनं कुर्वन्ति समतलीकुर्वन्ति और तस्य ये दग्ध्वा तस्य ये किं भवति स्टव् इति नामधेयः तस्य दाहं कुर्वन्ति तदनन्तरं फलप्रापणबीजानि प्रथयित्वा तदनन्तरं बीजानां वपनं कुर्वन्ति तदनन्तरं जलेन आप्याय्य जलेन सिञ्चनं कुर्वन्ति तदनन्तरं शान्तसन्तापो व्याप्नुवन् विविधं फलं तदनन्तरं कृषिः इदानीं सुपच्यं भवति तदानीं विविधं फलं प्राप्यते तेन बहु आह्लादं प्राप्यते आह्लादं भवति इतीव सेयं षष्ठी परामुने सा षष्ठी बीजं पराषष्ठी बीजं तादृशम् एव भवति इति ते दर्शिता सश्वत् शक्ति सा षोडशाक्षरी। अच्छा इदानीं सुदर्शन गायत्री एकवारं पुनः हिन्द्यां पठ्यताम्। हे नारद श्वेत कहा जाने वाला व्यापक अ से आक्रांत केवल आह्लाद अर्थात फट यह सुदर्शन का षष्ठ स्थूल बीज कहा जाता है। इस प्रकार हे मुने श्री नारद षष्ठ बीज को 3 प्रकार से हमने आपसे कहा। जिस प्रकार धान की क्यारी बनाने वाला कृषक सर्वप्रथम खेत में रहने वाले निरर्थक वृक्षों को काटकर उसे जला देता है, फिर उसे जल में से सिंचन कर फल प्राप्त कराने वाले उत्तम बीजों को बो देता है, फिर धीरे धीरे उसे बढ़ाकर अनेक प्रकार के फलों की प्राप्ति कर अपना श्रम दूर कर देता है तथा प्रसन्नता प्राप्त करता है, उसी प्रकार हे मुने यह षष्ठ बीज सर्वोत्कृष्ट है। इस प्रकार मैंने आपसे निरंतर शक्ति से परिपूर्ण षोडशाक्षरी बीज का वर्णन किया।
ये षोडशाक्षरी बीजेत्र आहत्य प्रथमम् आहत्य एतावता सर्वेषाम् अत्र वर्णनं जातम्। सुदर्शन गायत्री स्वशक्त्या तु समाक्रांत्या गायत्री सेयम् इंगिता। स्वशक्त्या तु समाक्रांता गायत्री सा इदं गायत्री ईरिता। अस्य हिन्द्यां गायत्री धीतिराजाय विद्महे चक्रराजाय धीमहि तन्नः चक्रः प्रचोदयात्। ये सुदर्शन गायत्री वर्तते। स्वशक्त्या तु समाक्रांता गायत्री सा इयम् ईरिता। अच्छा, अस्मिन् काचित् भिन्ना गायत्री भविष्यति, अत्र तस्य उल्लेखः नास्ति। ऐषा सौदर्शनी शक्तिर्भवबीज क्षयङ्करी जप्तार्चिता हुताध्याता तारयतीव साधकम्। अस्याः प्रातिस्विकं बीजं चतुर्थं कूटमुत्तमं स्मृता प्रातिस्विकी शक्तिः तृप्तिः सोमा मृतात्मिका। अस्य चतुर्थबीजस्य एकैकस्याः शक्तिः सोम अमृतात्मिका शक्तिः तृप्ति इति नामधेया शक्तिः वर्तते। ये विष्णोः सम्बन्धात् सर्वज्ञ नित्यतृप्तिः, सा नित्यतृप्तिः एव अस्य एकैकस्य प्रत्यक्षरस्य तृप्तिः एव शक्तिः। अक्षरादादि अक्षरात् सोमामृतात्मिका इति पदं वर्तते। सोमामृतात्मिका, सोममपि अमृतम् अमृतमपि सोमं, सोमामृतात्मिका भविष्यति। तृप्त शक्तिः इति एकवचनम् अस्ति, तो सा एव शक्तिः सोमात्मिका अमृतात्मिका च। सोमामृतात्मिका सा शक्तिः तृप्तिनामधेया वर्तते। अक्षरादादिमादस्याः आदिमादक्षर अस्याः अक्षरस्याः सूक्तं पौरुषमुत्तमम्। आदिमाक्षरः सहस्रशीर्घा इत्यस्य प्रथमः अक्षरः सकार। द्वितीयाक्षरसम्भूतं सूक्तं नाम मुने मुने हिरण्यवर्णां हरिणीं हकार। संक्षेपतः सहयोर्यत् स्मृतं ज्ञानं तत् सहस्रारम् उच्यते। सकारस्य ज्ञानं हकारस्य ज्ञानं तत् सहस्रारम्। सहोबलं समाख्यातं, सह नाम बलं, यत्तत् स्रवत्यखिलेन यत् तत्सहस्रं समाख्यातम् अनन्तं प्राणनं च। अरं ज्ञानम् इदानीं सहस्रार इति पदस्य सकारेण सूक्तस्य प्रथमाक्षरः, श्रीसूक्तस्य प्रथमाक्षरः, उभयोः यत् ज्ञानं भवति सः इत्यस्य बलं यत् स्रवति अखिलेन येन सर्वं स्रवति तत्सहस्रं समाख्यातम् अनन्तं प्राणनं च। तत्र अनन्तं सहस्रशब्दो अनन्तवाच्यः अनन्तवाचकः। अत्रापि नैरुक्तिकी एव अस्य व्युत्पत्तिः वर्तते। क्वचित् हस्रा, तत्र सहस्रारचक्रम् इति हस्रा सह अकार सकारेण सह बीजाक्षरम् इति केनचित् अस्य अर्थः एवं विधः कृतम्। तत्सहस्रं समाख्यातम् अनन्तं प्राणनं चेत् तदनन्तप्राणं सहस्रम् एव अनन्तः। ज्ञानं समाख्यातं नित्यशुद्धं निरञ्जनं। ज्ञानक्रियात्मिका शक्तिरिति सौदर्शिनी कला। तो सहस्रा इति शब्देन ज्ञानक्रियात्मिका सौदर्शिनी कला भवति, तस्याः ग्रहणं भवति। सा च अनन्तरूप। सम्प्राप्योदयमुद्दामं भुवनस्य कृते स्वयं प्राणसूर्यात्मिका भूत्वा परमात्मस्वरूपिणी निहत्य दुरितं शश्वत् विश्वम् आप्याययन्त्यपि श्वेता प्रसन्नभूयिष्ठा स्वयमानन्दते मुहुः संहृतैर्विगृहीतैश्च वाक्यैर्वर्णैः पदैरपि लेशतोऽर्थगतिः प्रोक्ता विस्तृत्या नैव शक्यते। सा शक्तिः प्राणसूर्यात्मिका भूत्वा अर्थात परमात्मस्वरूपिणी भवति। संप्राप्य उदयम् उद्दामं भुवनस्य कृते एक सृष्ट्यर्थं सा एव प्राणसूर्यात्मिका भूत्वा परमात्मस्वरूपिणी भूत्वा निहितं दुरितम् अशेषं दुरितं
दुरितं नाशयति शश्वत विश्वम् आप्याय यन्त्यपि और विश्वम् आप्याययन्ति अर्थात आप्यायनं भवति स्व अमृत रूपेण विश्वं सिञ्चयति अमृत आप्यायनं भवति सिञ्चनं सेकः शश्वत विश्वम् आप्यायति इति धातुः शश्वत विश्वम् आप्यायति सदैव आप्यायति तृप्तां स्वतः तृप्ता विश्वं तर्पयति तृप्तां तर्पयन्तीं पदमे स्थितां पदमवर्णां तामिहो बहवये श्रियं श्वेता प्रसन्न भूयिष्ठा स्वयं आनंदते मुहुः स्वयं आनंद रूपिणी और श्वेताः धवलवर्णाः श्वेता यत्र मतान्तरे सरस्वती मतान्तरे लक्ष्मी अपि श्वेतवर्णा भवति प्रसन्न भूयिष्ठा स्वयं आनंदते मुहुः संहृते विगृहीतैश्च वाक्येर वर्णैः पदैरपि सा संहृतैः विगृहीते प्रसृतैः वाक्यैः वर्णैः पदैः यत् अस्माभिः तावता यत् प्रोक्तं तत् लेशतो अर्थगतिः प्रोक्ता तत् संक्षेपेणैव प्रोक्तं कथं संक्षेपेण प्रोक्तं लेशता कथं प्रोक्तं यतो हि विस्तृत्य नैव शक्यते सहस्र इत्यस्य अनन्तपरत्वात् विस्तरेण तस्य प्रतिपादनं न शक्यते अतएव अस्माभिः संक्षेपेण अंशमात्रम् एव तावत् व्याख्यातम् प्रणवेन समाक्रांता श्रेयं सप्ताक्षरी मता सहस्रार ओम फट् यदि प्रणवपूर्वं भवति सा एव किं भवति सप्ताक्षरी भवति सप्ताक्षरी भवति ओम सहस्रार ओम फट् इति ओम सहस्रार स्वशक्त्या च समाक्रांता श्रेयमष्टाक्षरी स्मृता स्वशक्त्याः भवति ह्रीं ह्रीं इति ओम ह्रीं कारेण श्रीं अष्टाक्षरी जाता नवाक्षरी श्रिया समेता ह्रीं ह्रीं इत्यनेन स्वशक्त्या नाम ह्रीं हृल्लेखया समाक्रांता अष्टाक्षरी श्रिया समेता भूयोपि स्मृता सैषा नवाक्षरी श्री बीजोपेता नवाक्षरी भवति ओम ह्रीं श्रीं सहस्रार ओम फट् इति रीत्या अंगसिद्ध्यर्थाङ्गमुद्राः लक्ष्मी श्रीसूक्तोमपि यदि श्वेतकमलेन यदि वयं होमं कुर्मः तर्हि ज्ञानम् आप्नोति यदि रक्तवर्णात् तत्र शुक्ला वर्तते यद्यपि तत्र किं वर्तते अरुणाः सरस्वत्याः लक्ष्म्याः वर्तते किन्तु अत्र श्वेता शुक्ला अस्य परिशिष्टे सूक्ते पद्मे स्थितां पता सर्वान्ते किं वर्तते धर्मग्निं धर्मवायु धनुसूर्यो धनु सोमो वेद सोम मनसो मह्यं दातु न क्रोधः न लोभो नाशो सरसिजनिलये सरोजहस्ते धवलतमां शुभगन्धमाल्यशुभे भगवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् इति वर्तते तत्र श्वेतवर्णा इति लक्ष्मी अथास्याः अंगसिद्ध्यर्थम् एकमंगं निशामय चंद्रांशम् उद्धरेत् सूर्यं पूर्वम् अप्रमेयेण भूषयेत् अंगानि अंग प्रत्यंग इत्यादीनां सिद्ध्यर्थं यद्वा षडङ्गन्यासादौ यद्भवति तस्य श्वः पाठः चलिष्यति नारायणः परो यद्व्यक्तादण्डमव्यक्तसम्भवम् अंडस्यान्तस्त्विमे लोकाः सप्तदीपा च मेदिनी व्यक्तसम्भवः कः अधिकारः धवलनलिनराजतचन्द्रमध्ये निषण्णं करधतवरपाशं साभयं साङ्कुशं च अमृतकलशविद्याज्ञान साङ्कुशं च दधत साभयं साङ्कुशं च गलदमृतरसां मंक्षु संवादयन्तं गलदमृतरसार्धं चन्द्रभगिन्यर्घनेत्रं स्वकरकलितमुद्रावीतपाशाक्षमालां स्फटिकरजतमुक्ता गौरमीशं नमामि द्वारेशानवरन्द्रगा हृदयगो वास्तुर्गणेशो मनः शब्दाद्याः
गुरवः समीपशक्त्वाधार शक्त्यात्मकं चिद्देवोऽथ महाविभूति सहितं चिद्देवोऽथ महाविभूति चिद्देवोऽथ महा विमर्श शक्ति सहितः शाकुण्डमङ्गलावती लोकेश करुणालयस्य महिमा तं नेत्रनाथं नवमाधिकारः नवमः अधिकार। ये पृष्ठ संख्या आम पुस्तकं वर्तते मम पार्श्वे। अच्छा, भिन्नं पुस्तकम् अस्ति। भिन्नं पुस्तकं वर्तते। ये भवतां सन्ति दिवाकर महाभाग जी इदानीं गृहे सन्ति। भवान् गृहे स्थितः क्वचित् अन्यत्र वा? अन्यत्र अस्मि स्वामिकरण। अच्छा अच्छा अच्छा। तो ये कः दशमः अधिकारः द्वादश नवमोऽधिकारः नवमः ह्यः अस्माभिः अधीतम्। अष्टपर्यन्तम् अधीतं। नवमः यत् तत्र ध्यानादिकम् आसीत्। ध्यानादिकं स्थूल भगवतः पंचवक्त्रं दशभुजात्मकं ध्यानं कस्मिन् हस्ते किं किं गृहीतम् इत्यत्र यः अस्माभिः अध्ययनं कृतम्। अद्य भैरवरूपं रौद्ररूपं भविष्यति। यक्षानुरूपा बलिः भवति। इदानीं रोगः चिकित्सितुं सुकरः पुष्टिकरः, तदानीं पुष्टिकरः ध्यानः। इदानीं दशमोऽध्यायः परानुग्रहे वाकाश्रितसादाशिवाकृतिः मृत्युजित जयति श्रीमत्शङ्करं नेत्रमद्वयम्। एतावता नवमोऽधिकार। दशमे पाशिराशकवलीकृतिदक्षं दक्षिणं वपुरघोरममोघं भैरवं श्रयदनुग्ररहेतु शङ्करं जेति नेत्रम् अनुत्रम्। अत्र पाशराशिः येन यत् पाशराशिं कवलीकृतं भोक्तुं यः दक्षः पटुः तद् भगवतः दक्षिणं वपुः अर्थात दक्षिणाशामुखं वपुरघोरम् अघोरम् अमोघं भैरवं शरीरं श्रयत तस्य तमाश्रयत तस्य आश्रयं क्रियतां तमाश्रीयतां। किमर्थम्? अनुग्ररहेतुः शाङ्करं जयति नेत्रम् अनुत्रम्। अणुभावात् शाङ्करं जयति नेत्रं, शाङ्करं नेत्रम् अर्थात् नेत्र इत्यस्य ने ज्ञानार्थं धातुः, त्र अज्ञानात् पशुपाशात् त्रायते त्राणधर्मात् नेत्रम् इत्यस्य विगते अधिकारे नेत्रम् इत्यस्य व्युत्पत्तिः एवं कृतम् आसीत्। तत्र अणुत्रम् अणुभावं संकोचं विभुत्वं किंचित् कर्तृत्वम् इत्यादि संकोचात् त्राणाय परित्राणाय भैरवं शरीरं श्रयत। पूर्वोद्दिष्ट भैरवात्मतां भगवतो निर्णेतुं श्री भगवान् उवाच अथेदानीं प्रवक्ष्यामि भैरवागम भेदितं भिन्नाञ्जन जयप्रख्यं कल्पान्तदहनात्मकं। पूर्वे नवमे अधिकारे भगवतः स्थितं धवलं चन्द्ररूपं किं सौम्यं रूपं वर्णितम् आसीत्। इदानीं भिन्नाञ्जन जयप्रख्यं कल्पान्तदहनो दहनात्मकं यः कालाग्निरुद्रः भवति कल्पान्ते तादृशं भिन्नाञ्जनचयप्रख्यम् अञ्जनं कज्जलं कृष्णवर्णं तस्य प्रचयः यद्भवति पर्वतसदृशं तादृशं रूपं पंचवक्त्रं पंचनेत्रं शवारूढं शवम् आक्राम्य पदा तो उपरि स्थितः दशबाहुं भयानक। तस्यैव भगवतः मृत्युजित् भट्टारकस्य इदानीं रौद्रं रूपं व्याख्यायते। पंचवक्त्रं दशवारूढं दशबाहुं भयानकं क्षपामुखगणप्रख्यं क्षपामुख रात्रिचराणां
भूमिचराणां राक्षसानां गणप्रख्यं मुखगणप्रख्यं तेषु अन्यतमः गर्जन्तं भीषणस्वनं भीषणेन स्वरेण स गर्जयन् एवं विधं भगवन्तं मृत्युजित् भट्टारकं ध्यायेत् तं प्रकालवदनं भ्रुकुटीकुटिलेक्षणं सिंहासनपदारूढं व्यालहारैर्विभूषितं शरीरं तस्य दंष्ट्राभिः अतीव विकरालं भवति। कुटिलेक्षणम् आकुञ्चिता भ्रुकुटी भ्रूमध्यः तेन कुटिलेक्षणं नाम यत् अतीव तिरश्चीनं जनान् भीषयन् व्याधि इत्यादीन् भीषयन् कुटिलेक्षणः क्रूरदृष्ट्या दृष्टिवान् सिंहासनपदारूढं सिंहासनं स्वशरीरेण सिंहासनम् आरुहति। मन्ये अत्र भविष्यति सिंहासनसमारूढं व्यालहारैर्विभूषितं नानाविधैः सर्पादिभिः विभूषितः कपालमालाभरणं दारितास्यं महातनुं कपालमाला कपालमुण्डानां मालिकया भूषितः दारितास्यं मुखं आस्यं विस्तीर्णं मुखं यस्य तादृशं महातनुम् अतीव विशालकायः गजत्वक्प्रावृतपटं शशाङ्ककृतशेखरं गजचर्मणा प्रावृतपटं गजचर्मणा शरीरम् आवेष्टते और मूर्धनि स्थाने शशाङ्कः अर्थात चंद्रमा विराजमानः कपाल खडवाङ्गधरं खड्गखेटकधारिणं पाशाङ्कुशधरं देवं वरदाभयपाणिकम् अत्र कति सन्ति एकः कपालः द्वितीयः खट्वाङ्गः तृतीये खड्गः और खड्गखेटः खेट कश्चित् ये खेटकः भवति ये कश्चित् आयुधविशेषः पाशाङ्कुशः वराभयः वज्रहस्तं महावीरं परशुः परशुआयुधः एवं अत्र मन्ये अष्टबाहो वर्तते 1 2 3 4 5 6 7 7 8 9 10 एकादश वरद अभय द्वादश भुजा भैरवं पूजयित्वा तो तस्योत्संगतां स्मरेत् एवं विधं भैरवं संपूज्य तस्य उत्संगगतां भगवतीं स्मरेत् कीदृशी प्रलयाग्निसमाकारां लाक्षासिन्दूरसप्रभां रक्तवर्णां प्रलयाग्निकल्पां लाक्षासिन्दूररसेन रसवत् रक्तवर्णां ऊर्ध्वकेशीं यस्य केशाः उपरि उत्थिताः सन्ति सा च महाकाया विकराला सुभीषणा महोदरीं बृहत् यस्य पंचवक्त्रां पंचनेत्रवती एकस्मिन् वक्त्रे नेत्रत्रयसो विभूषितां नखरालां पंक्तयः कोटराक्षीं वृक्षे कोटराणि सन्ति कोटराः यद्वत् कोटरा भवन्ति विशालकाया तद्वत् अक्षिणी यस्याः सा कोटराक्षी मुण्डमालया भूषिता भैरवोक्तभुजा अर्थात् 10 भुजाः सन्ति भैरवायुधधारिणीं भैरव अनुरूपा भैरवेण स्वस्व हस्ते यत्किमपि धारितं तद्वत् भैरव्या अपि धार्यते इच्छाशक्तिरिति ख्यातां स्वच्छन्दोत्सङ्गगामिनी स्वच्छन्दभैरवस्य उत्सङ्गे स्थिता सा इच्छाशक्तिः अघोरेशीति विख्याताम् एतदुरूपधरां स्मरेत् नाम तस्य भगवत्या नाम किमस्ति अघोरेशी भगवत्याः अघोरेशी इति नाम भवति तादृशीं भगवतीम् एतदुरूपधरां स्मरेत् ये रौद्ररूपं देव्याः और देवश्च च एवं विधा भवति भैरवागमेषु दक्षिणस्रोत समुत्थेषु स्वच्छन्दचण्डत्रिशुरो भैरवादिषु भेदितं भेदसंहारित्वेन दीप्तविशिष्टरूपतया प्रतिपादितं भगवतो मृत्युजितः स्वरूपं वक्ष्यामि
तो एतावता भैरवागमेषु वाममार्गे इदानीं दक्षिणस्रोतः समुत्थेषु दक्षिणस्रोतः स्रोतः भवति आगमानां स्रोतः पंचमुखा पंचस्रोताः सन्ति पंचस्रोताः तेषु दक्षिणस्रोतात् स्वच्छन्दतन्त्रं चण्डतन्त्रं त्रिशूलो भैरवतन्त्रम् इत्यादिषु भेदसंहारित्वेन दीप्तिविशिष्टरूपतया प्रतिपादितं यद् भगवतः मृत्युञ्जयस्य मृत्युजित् भट्टारकस्य यत् स्वरूपं भवति तदग्रे वक्ष्यते भिन्न इत्यादि। अच्छा, शवो अत्र सदाशिवः ब्रह्मो विष्णु महेशानं शवान्तं परिकल्पयेत्। शवः सदाशिवस्य इति नेत्र एषां मते नाभिकमलात् तत्र पुरुषः ध्यायते, तस्य नाभिकमलात् प्रहसन्तम् अचेतनं स भवति सदाशिवः। तस्य नाभि समुत्थितः एकं त्रिशूलं भवति, तस्य त्रिशूलोपरि भगवत्याः ध्यानं क्रियते। भेदसंहृतत्वेन अतिकृष्णमहादीप्तरूपोक्ता यदा स्वच्छन्दे ब्रह्म विष्णु महेशानं शवान्तं परिकल्पयेत् इति गर्जन्तम् इति नादपरामर्श। अच्छा, ये तस्यैव उपरि यत् अस्माभिः पठितं तस्यैव उद्योतटीका भवति। उद्योतटीकायां दारितं व्यात्तमाननं यस्य गजत्वगेव प्रावृतः प्रावणीकृतो पटो येन तत्र भैरव छन्द चण्ड त्रिशूलो भैरवादिषु यत् रूपं प्रोक्तं तदुपरि प्रोक्तं तस्यैव उद्योतः अत्र वर्तते। पूजयित्वा अनेनैव मन्त्रेण हृदयाङ्ग गर्जन प्रावणी कपाल इत्यादि सव्यापसव्येन दशभुजत्व निर्णयाय पूजयित्वा अनेनैव मन्त्रेण, अनेन मन्त्रेण नाम अनेन मन्त्रेण हाँ, यत् पुरा उद्धार यस्य मन्त्रे पुरा उद्धारः कृतं प्रणवः शाश्वतः तदनन्तरम् अमृतबीजम्। अनेनैव मन्त्रेण हृदय अंगसहित मुक्तवक्षमाण स्थित्या अमुषी एव सर्वत्र अधिकारात्। ओम जूम सह इति ओम हृदयाय नमः, जूम शिरसि स्वाहा, सवशिवाय ओम दृष्टाभ्यां नमः, ओम जूम तर्णीभ्यां नमः स्वाहा। तो तत्र पुरा यद्यपि भेदानां प्रायशः पुरा सप्तमे अष्टमे अधिकारे प्रोक्तं तत्पुरुषे ईशान वामदेव सद्युजातादि इत्यादिभिः कराङ्गन्यासानाम् आवश्यकता अत्र नास्ति। इत्यनेनैव सर्वं वयमपि कुर्मः। मृत्युञ्जय विधाने वयमपि अत्र मृत्युञ्जयादि होमकरणे तदेव एतावता एव कुर्मः। क्रमे अस्मात् अस्य जुंसा मां पालय पालय स्वाहा इत्यादिकं वर्तते। रश्मिसृगावर्धने यत् श्रीक्रमे जुंसः मां पालय पालय इत्यादिकं रोगान् रक्षय रक्षय आयुर्वर्धय पालय पालय वर्तते, एतावत् वर्तते। किन्तु कराङ्गन्यासादिकं सर्वम् अमुष्यैव सर्वत्राधिकारस्यैव मन्त्रस्य सर्वत्र अधिकारः। वाममार्गेण वा स्यात् दक्षिणमार्गेण वा स्यात् सौम्यं रूपं स्यात् और भैरवं रौद्रं वा रूपं स्यात् तेनैव। शवाक्रान्तं शवः अत्र सदाशिव अपेक्षया इच्छाशक्तिरित्यनेन आकृतिमत्वेपि परव्याप्तिसारत्वम् उक्तं। न विद्यते घोरं भेदप्रधानं रूपं च यासाम्। पराद्वय धाम प्रथनात्मा अनुग्रह कर्तॄणां ता अघोरा मरीचि रूपा। घोरम नाम भेद प्रधानम रूपम च यासां न विद्यते। यतु भेदः एव घोरं भवति। द्वैतमूलमहो दुःखं नान्यत् तस्यास्ति भेषजम्। तद्घोरं द्वैतं भवति। घोरं भेदाभेद प्रधान रूपं च यासां पराद्वय धाम प्रधानात्मक अनुग्रह कर्तॄणां मरीचिणां ता अघोरा मरीचिरूप। तद् घोरा मरीचिरूपा। मरीचिरूपाः शक्तयः तासाम् ईशीं स्वामिनीं स्मरेत् पूजार्थं ध्यायेत्।
यदत्र भैरवाकृतो रहस्यमस्ति तत् स्वच्छन्दोद्योते वितत्य मया दर्शितम्। तो स्वच्छन्दोद्योतः इदानीं स्वच्छन्दतन्त्रम् अध्येष्यामः तदानीं ये अस्य भैरवाकृतिः अस्य रहस्यं तत्र तदानीम् अध्येष्यामः। अत्र तु केवलं भैरवाकृति उल्लेखमात्रं वर्तते, अस्य रहस्यम् अत्र न प्रदत्तम्। एतत् च परिचिदात्मक स्वच्छन्द भैरवादिशक्त्या आत्मा भैरवीय यामल स्वरूपम्। रहस्यं संक्षेपेण प्रोक्तं भैरवीय यामलम्। भैरवः स्वच्छन्द भैरवः स्वच्छन्द भैरवी अनयोः अविनाभावः यामलः संघट्ट रूपं तत् स्वच्छन्द तन्त्रस्य यत् उद्योतः स्वच्छन्दोद्योते अनेन क्षेमेन्द्रेण अस्य विविच्य तत्र प्रतिपादितं, विस्तरेण प्रतिपादितं। सिद्धान्तेष्वपि निष्कल स्वतंत्र पारमेश व्याप्तेरभावात् स्वतंत्रेषु प्रोक्तं प्रच्छन्नं न स्फुटीकृतम्। स्वतंत्रेपि स्वतंत्रादौ सर्वतंत्रेपि तत्रापि यत् प्रोक्तं तत् निगूढम् अस्ति। तत्र बहु अस्य विवेचनं न कृतं। रौद्र सिद्धान्तेष्वपि निष्कल स्वतंत्र पारमेश व्याप्तेरभावात् तत्र निष्कल स्वतंत्र पारमेशः सिद्धान्तादि तंत्रेषु न स्वीक्रियते। तत्र व्याप्तेरभावात् सिद्धान्तेऽपि भगवतः मृत्युजित भट्टारकस्य एवं विधः भैरवं रूपं देव्याश्च भैरव्यात्मकत्वं तत्र न प्रकाशितं। केवलं गूढत्वात् तत्र ममाशयो न केनापि लक्षितो भुवि दुर्लभः स्थूलदृशो हि न रहस्यम् आमृष्टुं क्षमाः। तो एवं विधा मम आशयः केनापि भुवि न लक्षितः। तत्र गोपनीयत्वात् तत्र येषां तिरस्करणी अपि भवति येन केनापि स्थूलदृशाः ये स्थूलदृश्वानाः सन्ति आगम मर्मम् अविज्ञाय ये केवलम् आकृतिमात्रम् इच्छन्ति तेषाम् अबोधगम्यः विषयः आमृष्टुं न रहस्यम् आमृष्टुं क्षमाः। ते रहस्य एवं विधं रहस्यं विमृष्टुं न शक्नुवन्ति। तथा च श्रीकालोत्तरेऽपि ङादाख्या यत् परं बीजं ङादाख्यं ङकारात् परं किं भवति चकारः इत्यादि पंचैतानि तु तत्त्वानि यैर्व्याप्यमखिलं जगत् इति एवं ज्ञात्वा महासेन स्वपचानपि दीक्षयेत् इत्यादि अतिरहस्यमन्यथा व्याकुप्येत एतत् प्रासंगिकं मुक्त्वा प्रकृतमाह निग्रहणाद्येषु पापेषु क्षय हेतवे गोषु ब्राह्मणेषु रक्षार्थं शान्तौ पुष्टौ सदा यजेत् व्याधिकृतं निग्रहणम् आक्रमणम् आदिशब्दाद् आध्यायादयः तेषु पापेषु शान्तिषु रक्षाशान्तिपुष्ट्यर्थं चेत् एतद् भैरवयामलं यजेत् गोब्राह्मणेषु इत्येतदन्ता सप्तम्याः षष्ठे यत् भैरवयामलं यत् पुरा प्रोक्तं भगवतः अतीव विकरालं रूपं तस्य उत्संगे स्थिताया भैरव्यापि यत् विकरालं रूपं प्रोक्तं तत् कथं भवति निग्रहणादिषु व्याधिनिग्रहाय कश्चित् उग्रेण व्याधिना यदानीं ग्रस्तः अच्छा पंचैतानि तत्त्वानि यैर्वाप्यमखिलं जगत् ङादाख्यं यत् परं बीजं श्रीकालो ङादाख्यं यत् ङ इत्यस्य परं बीजं किं भवति ङञण न म नहीं यत् अनया रीत्या तु ङादाख्यं यत् परं बीजं तु ङादाख्यं यत् परं बीजं तत्र ङकार एव तावत् पंचैतानि तत्त्वानि एकस्मिन् न जाण ग ङ य ण न म पंचतत्त्वानां ग्रहणं भवति कस्मिंश्चित् तन्त्रविशेषे यैर्व्याप्तमखिलं यतोहि यदि ङादाख्यं यत् परं बीजम् इत्यस्य ङकारस्य परं बीजम् इति स्यात्
तर्हि तु चकारं आयाति। चकारः चकारस्य क्वापि पंचतत्वात्मकत्वेन नास्ति। तो एभ्यः सर्वं जगत् व्याप्तम्। एवं ज्ञात्वा महासेन शपचानपि दीक्षयेत्। येन एवं रहस्यं ज्ञातं शपचानपि दीक्षयेत्, अर्थात् सः शपाकानपि यदि दीक्षां दद्यात् तस्य किमपि न व्येति, तस्य प्रत्यवायः न भवति इत्यादि अतिरहस्यम् अन्यथा व्याकुप्येत। एतत् प्रासंगिकं मुक्त्वा प्रकृतं माह। तो एतावता ये प्रासंगिकं प्रोक्तं। इतः यदि अधिकं यदि वयं वक्ष्यामः तर्हि व्याकोपः स्यात् देवतादीनाम्। एतत् प्रासंगिकं मुक्त्वा प्रकृतं माह व्याधिनिग्रहणाद्येषु पापेषु क्षयहेतवे। व्याधीनां निग्रहार्थं पापानां क्षयार्थं गोब्राह्मणेषु गवां रक्षार्थं ब्राह्मणानां रक्षार्थं शान्तौ शान्तिकर्मणि पुष्टिकर्मणि सदा यजेत्। अथवा हिमकुन्देन्दुमुक्ताफलसमद्युतिं। यदि येषां गोब्राह्मणानां रक्षणार्थं शान्तिपुष्टि इत्यादीनां वर्धनम् इत्यादि निमित्तं व्याधि निग्रहाय पापानां क्षयार्थं क्रियते, तर्हि तु किं कुर्यात्? ये पुरा यत् भैरवं रूपं प्रोक्तं तस्य अर्चनादिकं कुर्यात्। नो चेत् आदिशब्दाद् आदाध्यादयः तेषु पापेषु शान्त्यर्थं गोब्राह्मणेषु इत्यन्तात् सप्तम्य अथवा वैकल्पिकेन हिमकुन्देन्दुमुक्ताफलसमद्युतिं चन्द्रकोटिसमप्रख्यं स्फटिकाचलसन्निभम्। कीदृशं ध्यायेत्? हिमकुन्देन्दुमुक्ताफलसमद्युतिं श्वेतवर्णं धवलं। तन्त्रसारे कथं त्रिश्वेतैः सर्वश्वेतैः श्वेतपुष्प श्वेत सर्वं तत्र श्वेतवर्णमेव शान्तिपुष्ट्यर्थं सितयागः अथवा हिमकुन्देन्दु मुक्ताफलसमद्युतिं चन्द्रकोटिसमप्रख्यं स्फटिकाचलसन्निभम् एवं विधं ध्यायेत्। भैरवयामलं ध्यायेत्। कल्पान्तदहनप्रख्यं जपा किंशुकसन्निभं कोटिसूर्यसमप्याख्यं रक्तं वा तमनुस्मरेत्। अथवा पद्मरागे वैकल्पिकेन भैरवयामलं तत्र पुरा एकवारं प्रोक्तम् एव कल्पान्तदहनप्रख्यं तत्र असिताञ्जन कज्जलस्य अंजनसदृशं कृष्णवर्णम् आसीत्। भैरवयामले कल्पान्तदहनप्रख्यं जपा किंशुकसन्निभं रक्तवर्णम् अत्र अभिप्रेतम्। कोटिसूर्यसमाकारं रक्तं वा तमनुस्मरेत्। वैकल्पिकेन रक्तवर्णं ध्यायेत्, श्वेतवर्णं वा ध्यायेत्, अथवा पद्मरागाभं हरितालसमद्युतिम्। हरिताल पद्मरागः कथं भवति? श्वेतवर्णं रक्तवर्णं? पद्मरागः रक्तवर्णमेव भवति। रक्तवर्णं। हरितालसमद्युतिं। हरितालः हळदाल् इति हरितालिका हरिताल्ये आलक्तकम् हाँ जी तादृशं भगवतः मृत्युजित् भट्टारकस्य ध्यानं वा कुर्यात्। एका कथं नाना इत्याशङ्क्याः। तद् नानाविधध्यानस्य किं रहस्यं किं प्रयोजनम्? इच्छारूपधरं देवम् इच्छासिद्धिफलप्रदम्। चिद्भैरव एव तत् सिद्ध्याभिलाषुकाः तत्तत् साधकाशयेन इच्छया तद्रूपं गृह्णाति इत्यर्थः। यं यं भावं स्मरेद्यस्तं तं भूत्वा अवति। गौडपादकारिकायां विवर्तते। शताध्वनीय ब्राह्मणेऽपि वर्तते। सर्प इति सर्पविदः, रयि इति मनुष्याः, गन्धमिति गन्धर्वाः, रूपमित्यप्सरसाः। तो यं रूपम् अवलम्ब्य यं भावं दर्शयेत् यस्तु तं भूत्वा अवति। गीतायां वर्तते न, यो यथा मां प्रपद्यते तां तथैव भजा। यो यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्मिन्नेव अचलां श्रद्धां विदधाम्यहम्। स्वप्रवृत्त्यनुसारेण इच्छारूपधरं देवं देवताः भवन्त्येव इच्छारूपाः।
इंद्रः मायाभिः गुरुरूप ईयते देवम् इच्छा सिद्धि फलप्रदम् चिद्भैरवैव तत्तु इच्छा भेदेन नानारूपत्वे सति अपि चिद्भैरवः एक एव सिद्ध्यविलाशुकः तत्तत् साधकाशयेन इच्छा तद्रूपं गृह्णाति इत्यर्थः। अत्र उभयथा संगति यः यत्कामः यत् गो ब्राह्मणादि रक्षणार्थं गवां रक्षणार्थं ब्राह्मणानां रक्षणार्थं यद्वा एनसां पाप्मनां क्षयार्थं दुरितानां क्षयार्थम् उग्रं रूपम् इच्छति स भगवान् चिद्भैरवः उग्रं रूपं धृत्वा भवति। यद्वा उग्रं रूपं धृत्वा यः चिद्भैरवं मृत्युचिद्भट्टारकं ध्यायति तस्य गोब्राह्मणादीनां रक्षा भवति। यः पुष्टिकर्म इच्छति शान्तिकर्म इच्छति भगवान् तद्रूपं गृह्णाति तेन रूपेण तम् अनुगृह्णाति। यद्वा सौम्यं रूपं धात्वा पुष्टि इत्यादि फलं भवति। उभयथाश्च संगतिः सुष्ठुतरा भवति। यादृशेनैव बहुशः साधकस्तमनुस्मरेत् तादृशं भजते रूपं सिद्धिप्रदं शुभं। स्पष्टं और दिवाकर जी चंद्रकोटि इत्यादि रूपं देवं न प्राग्वशवारूढ़म् अपितु पद्ममध्यस्थितं ध्यायेत पूजयेत विधिना ततः। शांति पुष्टि इत्यादि कर्माणां कृते चंद्रारू धवल नलिन राजत चंद्रमध्ये निषण्णं करधत वरपाशं साभयं सांकुशं च गलदमृतरसार्द्रं चंद्रभग्निरकनेत्रम् इत्यादि पद्म मध्यस्थितं ध्यायेत् पूजयेत् विधिना ततः। यथारूप यथानुरूप नैवेद्य पुष्पधूपासवैर्विभो। अत्र आसवः कश्चित् विधिः निरोधार्घदानादिः यदुक्तं स्वच्छन्दे पदा पश्चादर्घः प्रदातव्या सुरया सुसुगन्धया। सुरया अपि अर्घ्यादिदानं विधीयते किन्तु सुगन्धया सुगन्धि अस्मिन् सुरायां तु कटुः दुर्गन्धी समायात् किन्तु अत्र सुरा इति पदेन कुलार्णवे यादृशी सुरा विधिपूर्वकं निर्मीयते तस्याः एव अत्र प्रसङ्गः। द्राक्षारसेन ब्राह्मणादीनां वर्णानां कृते सुरा भवति गौडी जले गुड इति गुडपिण्डं प्रविगाल्य जले तस्यैव सुरा इति पर्यायः भवति। निमित्तेन द्रव्येण यत्र सुरादीनाम् अन्त्यजादीनां यत्र सुरादीनां विधानम् अस्ति तत्र वास्तविकया सुरया किन्तु तत्रापि सुरभिः सुगन्धया विप्राक्षोणे भुजै विशस्तदितरे क्षीराज्यमध्वासवै। क्षीरेण ब्राह्मणाः आज्येन क्षत्रियाः मधुना वैश्याः आसवेन अन्त्यजा। यथानुरूपं ध्यानानुसारी तत्र यथानुरूपं तत्र सुरया सुसुगन्धया। अत्र सुरा इति केवलं रौद्ररूपे सुरा समर्प्यते। प्रोक्तं भैरवयामलस्य सम्मुखं प्राग दक्षिण पश्चिम वामदिषु दिक्षु सिद्धारक्ता शुष्कोत्पलहस्ताख्या देवी क्रमेण आदिशति गोक्षीरसदृशीं देवीं हारहाससमप्रभां। तत्तत् दिक्षु देव्याः मतान्तरे तत्तत् दिक्षु वक्त्रं यतो हि भगवती अपि पंचवक्त्रात्मिका। तत्र भैरवे रूपे यत् प्रोक्तम् आसीत् तत्र देव्याः उत्संगे स्थिता रक्तवर्णा भगवती अपि पंचमुखी। तस्याः मुखानां प्रागौदग इत्यादि दिक्षु सिद्धा रक्त शुष्कोत्पलहस्ताख्या देवी क्रमेण आदिशति गोक्षीरसदृशं देवी हारहाससमप्रभां सुशुद्ध स्फटिकाख्यां कुन्देन्दु शशि निर्मलां चतुर्भुजां त्रिनेत्रां च वक्त्रेणैकेन भूषिताम्। चितांबरधरां देवीं सितहार विभूषितां सारंगासन संस्थां तु वज्रहस्तां महाबलां
पाशाङ्कुशधरां देवीं घण्टाध्वनिनादिनीं पूर्वस्यां दिशि तिष्ठन्ति देवदेवस्य सम्मुखीम्। अत्र मुखं भवति और तत्तत् देवदेवस्य तत्तद् दिक्षु पूर्वस्यां दिशि ईदृशी भगवती एवं रूपवती भगवती भवति। यस्तु धायति युक्तात्मा क्षिप्रं सिद्धत्य सौनराः इन्दुः कर्पूर सारंगो हरिणः। इन्दुः अत्र कर्पूर पर्यायः न तु चन्द्रमा। सारंगः हरिण पर्यायः। एता देवी देवाः भगवताः आभिमुख्येन पूर्वस्यां दिशि देव्याः ईदृशं रूपं ध्यायेत्। सिद्धा मुक्त्वा रक्तामाः। ये अपरा देवी कस्मिन् दिशि भविष्यति? दक्षदिक् दक्षिणदिशायां। भगवत्याः दक्षिणदिशायां सूर्यकोटिसमप्रख्यां ज्वलताग्निसमप्रभां सिन्दूरराशिसदृशीं विद्युद्रूपं भयागरं रूपां भयङ्करां त्रिनेत्रां भीमवदनां सूक्ष्मकाय स्थूलकायां महोदरी। स्थूलाः पीवरा और तस्य उदरं विशालं भवति। उन्नतु लम्बोदरीं महोदरीं लम्बोदरीं लम्बकुचां प्रेतारूढ़ां महाबलां। प्रेतम् आरुह्य अत्र प्रेत इति पदेन यतो हि स्वयं भगवती भगवतः दक्षिणे भागे स्थिताः महाबला, तो प्रेतारूढ़ाम् इत्यस्य प्रेतः शवः अपि शक्यते सदाशिवः अपि शक्यते अर्थः। कपालमालाभरणां व्याघ्रचर्मकटिस्थलां गजचर्मोत्तरीयां च मुण्डमाला विभूषितां महोल्कामिव राजन्तीं भासयन्तीं दिगंबराम्। एवं विधाः दक्षदिक् संस्थितां चतुर्भुजाम् एकवक्त्रां खड्गखेटकधारिणीं कपाल खडवांगधराम्। अर्थात खड्ग खेटक कपाल खड्वांगधारिणी चतुर्षु बाहुषु दक्षिणस्यां दिशि एवं विधां कस्य भगवतः मृत्युजित भट्टारकस्य दक्षिणभागे भगवती ईदृशी स्थिताः इति स्मरेत ध्यानादिभिः। इदानीं किं भवति? दक्षिणभागे पश्चिमभागे कीदृशी भवति? कृष्णारुणा कृष्णवर्णा अरुणवर्णा महादीप्ता निरमांसा शुष्का कलेवराः विकृतान् मुखे यस्याः विकृतिर्भवति। सुशुष्कां कोटराक्षीं च एकवक्त्रां चतुर्भुजां त्रिनेत्रां भीमवदनां व्यालहारविभूषितां सर्पादिविभूषिता ऊर्ध्वकेशी तस्य केशाः उपरि ऊर्ध्वकेशी पठ्यताम्। ऊर्ध्वकेशी महाकाया मुण्डमाला विभूषिता स्नायुरज्जु निबद्धांगीं नरचर्मकटिच्छदां व्याघ्रचर्मां खड्गखेटकधारिणीं अन्त्रास्त्रं मांससम्पूर्ण पिटकं बिभ्रतीं करे रोटयन्तीं पिटकं भवति करण्डं टोकरी इति पदवाच्यं। तस्मिन् आन्त्र सृग रुधिरं मांस इत्यादिकं संवृतं तां हस्तेन धारयन्ति त्रोटयन्तीं महान्त्राणि पश्चिमायां कुम्भीरा दिवाकर महाभाग कुम्भीरासन संस्कृतः मत्स्य विषय कुम्भीरासन यथा दक्षिणास्यां दिशि भगवती शवोपरि स्थिता तद्वत् पश्चिमायां दिशि भगवती वर्तते कुम्भीरः। कुम्भीरः ये व्हेल् इति नामधेयः। व्हेल् नाम कश्चित् महामत्स्यः भवति। तिमिङ्गल महामत्स्यो तस्य आसने उपरि स्थिताः। सा देवदेवस्य सम्मुखाम् अर्थात देवदेव भगवान पूर्वाभिमुखः सा भगवती पश्चिमाभिमुखी। सुशुष्कत्वादेव स्नायु रज्जुषु निबद्धानि अंगानि यस्याः पिटकं पात्र विशेषः। यह कुंभीर उक्तः
स चैव मधुनोच्यते। उष्ट्रग्रीवो गजस्कन्धः। ये कुम्भीरः कीदृशः भवति? तस्य ग्रीवा उष्ट्रेण सहितः, गजसदृशः स्कन्धः, अश्वसहितः कर्णः, हुडाननः, हुट् नाम कश्चित् विशेषः, व्याडजङ्घः, व्याडजङ्घोपमाकारो, वज्रायुधनखोपमः, कूर्मपृष्ठः, कूर्मपृष्ठः मीनपुच्छः, कुम्भीरः परिकीर्तितः। कुलस्य मेषस्येवाननं यस्य, वज्राख्येनायुधेन नखोपमा यस्य। कुम्भीरः प्रायशः एवमेव तिमिङ्गलः महामत्स्यसदृशः भवति, जले निवसति। उत्पलहस्तामादाय नीलोत्पलदलश्यामा पठ्यताम्। नीलोत्पलदलश्यामा शारदाम्बरसन्निभ त्रिनेत्रा चैकवक्त्रा च नीलाम्बरभूषिता। पठ्यते कृष्णन् महाभागः बहुधा पठ्यते। सिंहपृष्ठसमारूढ शरचापकरोद्यता शक्तिहस्ता महादेवी ध्याता चेष्टफलप्रदा सिद्धा रक्ता तथा शुष्का तथा चोत्पलहस्तिका चतुर्दिक्षु स्थिता देव्यो भैरवस्य गणाम्बिके किंच विदुक्षुदूत्यो विन्यस्य वह्न्यादीशति पूर्वादिदिक्षु भगवत्याः यादृशं रूपं प्रोक्तं तत् उपवर्णितम्। इदानीं विदिक्षु, प्रागादिदिक्षु और विदिक्षु, आग्नेय, नैऋत्य, वायव्य, ईशान कोणेषु वह्न्यादि दिगन्ततः तत्र भगवत्याः रूपाणि कानि सन्ति? काली चैव कराली च महाकाली तथैव च भद्रकालीति विख्याता देवी रूपेण संस्थिता। किन्तु एता द्विभुजा देव्यः पद्मासनम् अवस्थिताः। द्विभुजा देव्यः पद्मासनम् अवस्थिताः। कार्तिका मुंडधारिण्यः किंकरा द्वारदेशतः कृतमुंड वीरकर्तिका, कर्तिका ये तेन मुंडादिधारिणी। क्रमेण चतुर्षु द्वारेषु क्रोधनो वृन्तकश्चैव कर्षणोऽथ गजाननः द्विभुजा विकृतास्याश्च खड्गखेटकपाणयः एतश्च देव्यष्टकस्य किङ्कराणां च मुख्यभैरवयामलपरिवारत्वे रूपमुक्तम्। गणानां काम्यविषय शान्त्यर्थं सिता सर्वे इत्यादि पूर्वमपि प्रोक्तम्। शान्त्यर्थे सिता, वश्ये रक्तं, स्तंभे पीता इत्यादिकं किङ्करान्तश्च परिवारो मूलमन्त्रेण पूज्य भाविरक्षा विधेये ज्ञातम्। तदाह अथेदानीं प्रवक्ष्यामि राजरक्षां विधानतः मन्त्रसम्पुटयोगेन मध्ये नाम समालिखेत् तदूर्ध्वे भैरवं देवम् अमृतेशं यजेत् प्रिये देव्यो देवेषु तेनैव तथैव आद्यन्ते योजिता। द्वितीये तृतीये वा मन्त्राणां यन्त्राणां वर्णनम् आसीत्। तत्र त्रिकोणं, षड्कोणम्, अष्टकोणं, द्वादशकोणम् इत्यादिकं। तस्य मध्ये किं लिख्यते? साध्यनां यस्य राज्ञां रक्षा विधीयते तस्य नाम लिखित्वा तस्य पूर्वं मन्त्रेण पश्चात् विलोमेन तस्य सम्पुटं क्रियते। तस्य यन्त्रस्य पूर्वं भैरवम्, अमृतेशं, देव्यो दलेषु देव्याः उक्ता इदानीं दिक्षु विदिक्षु देवीनां यत् रूपं प्रोक्तं तेषां दलेषु तथैवाद्यन्ते योजिताः। दूत्यः तथा नियोज्यांते मूलमन्त्रेण किङ्कराः। तत्र एकैकस्य देव्याः दूत्यः किङ्कराः तत्सर्वं पद्मबाह्ये सुशुल्कं तु लिखेत् तत् शशिमण्डलम्। चतुष्कोणं तद्बाह्ये वज्रलाञ्छनलाञ्छितं रोचना कुङ्कुमेनैव क्षीरेण सितया तथा कुङ्कुमस्थितया और कुङ्कुमेन तद् लिखित्वा पूजयेत् शान्तौ सर्वश्वेतोपचारेण तस्य पूजनं क्रियते राजरक्षार्थम्। इदानीं राजरक्षायाः प्रसङ्गः भवति। यथानुरूपनैवेद्यैर्घस्मरैर्बलिनासवै यथानुरूप तत्तद्देवतानाम् अनुरूपा यक्षानुरूपा बलिर्भवति।
देवतानां यथा अनुरूप नैवेद्येर घस्मरैः बलिनाशवे नैवेद्य घस्मरैः अतः अनुरूप देवैः बलिना आसवैः तान् पूजयेत्। गौरोचना कुंभ क्षीर शीतशर्करो लिखित पद्मकर्णिका मध्ये साध्यनाम प्राग्वद नेत्र मंत्र संपुटितं चंद्रमंडलगतं लिखित्वा तत्पृष्ठे शून्यमंडले लिखित्वा पूर्णचंद्रमंडले लिखित्वा तस्य पृष्ठे अमृतेश भैरवं प्रकरणात् सदिवीकं पूजयेत्। अतः स्पष्टं राजरक्षार्थं सर्वश्रेतोपचारैर् महासंभारैर् अर्चयेत्। ये विशेषतः राज रक्षार्थं सर्वश्रेतोपचारः प्रशस्यते। श्रीचरण अथर्ववेदिनां मन्त्रः वर्तते न तत्र राजरक्षार्थं राजरक्षार्थम् अथर्ववेदीया अपि सन्ति। किं कृणुष्वपाज इत्यादीनां कृष्णपाज इति मन्त्रेण कृष्णपाज प्रसिद्धिर्न पृथ्वीं जायराजे वामभागुञ्जिभेन दृष्ट्वेमनु प्रसिद्धन्द्रो नानोस्ता सविद्य रक्षसस्तपृष्ठे इति वर्तते। कृष्णपाज इति पञ्च कृणुष्वपाज इत्यादिभिः रक्षा क्रियते। अन्येनापि अन्यराजरक्षार्थं अस्मिन् अपि वर्तते अप्रतिरथसूक्ते वर्तते। घृतक्षीरसमायुक्तान् होमयेद्यस्तु यत्नधि यत्ने पराप्यायनादौ धीर्ध्यानसंविद्यस्य यदर्थं होमं कुर्यात् तस्य महाशान्तिर्भवेत्। क्षिप्रं गृहीतो यदि मृत्युना यद्यपि मृत्युनापि यद्याक्रान्तः राजप्रकृतयः एतत् भिषजाः अत्र ये भवन्ति किं नाम अमात्यादयः राजवैद्याः एभ्यः राजरक्षा करणीयं यतो हि राज्ये अराजकता मा भूत्। राजसु जीवत्सु सत्सु एव राज्ये सर्वं कार्यं सुष्ठु चलति। तदैव राज्ञां कृते पूजनादिभिः राज्ञां मृत्युनापि यद्याक्रान्तः साध्यः तस्य रक्षा चक्रार्चा होमतः शान्तिर्भवेत् इत्येव इति शिवं। व्याधीनामगदं दिव्यम् आधीनां मूलकर्तनं उपद्रवाणां दलनं श्रये चिन्नैत्रभैरवम्। राजरक्षा दशमे अधिकारे आसीत्। एकादशमे अधिकारे किमस्ति? दक्षिणस्रोतो अनुष्ठानात्मतां मृत्युजिन्नाथस्य प्रदर्श्य। इदानीं दक्षिणस्रोते यत् मृत्युजित् भगवतः अर्चना इत्यादि और सर्वसौभाग्य संभोग वमनं वामदर्शनं वाम नाम भवति शोभनं। तर्हि वामा इति योषिदादीनां पर्यायः वामा भवति। भवता अस्य वाम सूक्तम् अधीतं न वा? अस्य वामस्य फलितस्य होतुः अत्यश्नः शब्दः क्यों? वर्तते। अस्य वाम सूक्ते वाम इति पदस्य ततः निरुक्तं। वाम नाम शोभनं सर्वसौभाग्य संभोग वमनं वामदर्शनं दर्शयन् परमानन्दी नौमि नेत्रं त्रिशूलिनः भगवतः वामदर्शनम्। एतावता दक्षिणमार्गेण यत् रीत्या भवति इदानीं वामदर्शनात्मनेन आत्मगता भवति। अथेदानीं प्रवक्ष्यामि तन्त्रमुत्तरमुत्तमं मन्त्रेणानेन यष्टव्यं सर्वसिद्धिफलोदयम् उत्तमत्वं मस्य पराद्वयसारैः एतन्मन्त्रव्याप्तियुक्त्या एव। सर्वोपद्रव शान्त्यर्थम् अष्टपत्रे कुशेषये पूर्वोक्तमण्डले देवी मध्ये देवं चित्तुम्बुरं दशबाहं सुरेशानं पंचवक्त्रं त्रिलोचनं मूलमन्त्रन्यस्त आसनोपरि मूलेनैव विन्यस्य सदाशिवेन वपुषा वक्त्राण्यस्य प्रकल्पयेत्। मूलेनैव तं चादश्चन्द्रशिरसं राजीवासन संस्थितं हिमकुन्देन्दुधवलं तुहिनाचल संस्थितं
नागयज्ञोपवीतं च सर्वभूषणभूषितं सर्वाभरणसंयुक्तं व्याघ्रचर्मकटिस्थलं गजकर्मपरिधानं वृषारूढं महाबलं खड्गजन्मधरं देवं टङ्ककन्दलविभूषितं पाशाङ्कुशधरं देवं चक्रहस्ताब्दसूत्रिणं वरदाभयहस्तं च सर्वकल्पिषनाशनं ध्यायेत्। सर्वदिक्षु स्थिता देव्याः एवं विधं ध्यायेत्। चिन्मूर्तिदेवः राजीवासनं शुद्धविद्या पद्मव्याप्त्या तदुपरि वृषभो नादशक्तिव्याप्त्या शुद्ध विद्या पद्म व्याप्ता शुद्ध विद्या रूपी पद्म वर्तते। तदनन्तरं शुद्ध विद्या ईश्वर सदाशिवः नादः वृषभः नादशक्ति व्याप्या तदुपरि चिन्मयः देवः तदनन्तरं येषां टङ्क कन्द इत्यादीनामपि निदानं वर्तते सर्वेषाम् आयुधादीनां तस्य विस्तरः अत्र भविष्यति। उद्योतः स्वच्छन्दतन्त्रस्य उद्योते एतेषाम् आयुधानां रहस्यं वर्णितं। दूती किङ्कराः नाम जम्मणि मोहिनी सुभगा दुर्भगा इति दूतीनाम् अभिधानानि सन्ति। ये भगवतः सेवायां या काचन परिचारिकाः सन्ति किङ्करान् शृण्वतः परं क्रोधनो वृन्तकश्चैव गजकर्णो महाबलः तुम्बरुनाथस्य सव्यापसव्ये तुम्बरुनाथस्य तुम्बुरुः गन्धर्वः मन्यते। सव्ये गायत्री और सावित्री उपरि अंकुशः अधस्तात् माया। तदनन्तरं किङ्कराः समस्तमन्त्रचक्रस्य क्रमेण मूलमन्त्रेण योज्यानि तत्र मण्डलं विनिर्माय तस्य उपरि कस्य स्थानं वर्तते तत् विलिख्य यद्वा प्रतीकादिकं तत्र कोणेषु यद्वा चित्रेषु मूलमन्त्रेण एतेषाम् अर्चनं कृत्वा ध्यानमाह सितरक्तपीतकृष्णादिव्यो वै चतुरानना। सितरक्तपीतकृष्ण यत् ईश्वरस्य शक्तयः सन्ति। सीता रक्तपीतकृष्ण ईश्वरस्य शक्तयः सन्ति। दिव्याः चतुरानना देव्याः तासां मध्ये चतुर्भुजा त्रिनेत्रा टङ्ककन्दल इत्यादि धारिणी दण्ड अक्षसूत्रधरा प्रेतोपरि या विराजमानाः चतुर्भुजा सा विजया इति नामधेया। चतुर्वक्त्रा त्रिनेत्रा शरकारमुखधारिणी खड्गचर्मधरा देवी उलूकोपरि स्थिताः। अजिता पद्मगर्भा च चतुर्वक्त्रा चतुर्भुजा शक्तिघण्टाधरा देवी चर्मपट्टासि धारिणी पट्टिसधारिणी। चर्म ये ढाल इति देशभाषायां पट्टिश कश्चित् आयुधविशेषः। अश्वारूढ़ा महादेवी सर्वाभरणभूषिता भिन्नेन्द्र नीलसदृशी चतुर्वक्त्रा विभूषिता चतुर्भुजा त्रिनेत्रा च पाशाङ्कुशधरा तथा रत्नपात्रगदा हस्ता दिव्यासन सुसंस्थिता सौवर्णाम्बर संवीता स्वर्णभूषणभूषिता अपराजिता इत्यर्थः। स्वदिक्षु संस्थिता इष्टा ध्याता सिद्धि फलप्रदा। दिक्षु विदिक्षु दूत्यस्तद्रूपधारिण्य किन्तु वक्त्रैकभूषण। अत्र शीत और असित सित पीत रक्त कृष्ण इत्यादि चतुर्वक्त्रा न सन्ति किन्तु एक वक्त्रात्मिका एक वक्त्रैकभूषिता द्विभुजा त्रिनेत्रा च मुण्डकर्तरी भूषिता। एवं विदिक्षु दूतर्यः एवं विधा भवन्ति। मत्स्यः कूर्मस्तु मकारो भिकस्तासां आसनं। मत्स्यः कूर्मः मकरः मगर को करेंगे मंडूकः तासां तथासनं। तासां विदिक्षु स्थितानां देवी दूतीनाम् एका दूती मत्स्योपरि द्वितीया कूर्मोपरि तृतीया मकरोपरि चतुर्थी भेकोपरि स्थिता। किङ्करा खड्गहस्ताश्च द्विभुजाः चर्मधारिणः। किङ्कराः ते सर्वे खड्गहस्ताः और चर्मधारिणः। एकवक्त्रा त्रिनेत्राः भ्रुकुटी ध्याताः सिद्धिफलप्रदाः। सितादीत्यादि शब्दात् रक्तपीत कृष्णाः गायत्री रक्तवर्णा वक्त्रैकेन भूषिता
बद्धपद्मासनासीना ध्यानोन्मीलितलोचना सावित्री सितवर्णेन ध्यानान्तर्गतलोचना, ये सर्वे तुम्बुरुनाथस्य परितः। वामे गायत्री सावित्री पुरा तुम्बुरुनाथः यत् प्रोक्तं तन्मध्ये तुम्बुरुनाथः शिव एव यद्वा कश्चित् अन्यः सन्निधि देवता। तुम्बुरो नारदैव प्रसिद्धः शास्त्रेण। तुम्बुरो नारदैव प्रसिद्धः। तुम्बुरो नारद वीणागान मनोहरे इति चूर्णिकायां वर्तते। तुम्बुरु नारद पुस्तकाक्षसूत्रधरा इयं देवी गायत्री सावित्री च। पुरा यत् प्रोक्तं तुम्बुरोः दक्षवामभागे सावित्री और गायत्री च। आया कृष्णा महापटावगुहिन्या गुहिन्या संपुटाकारयुग्मतः महेत्येतेनाख्याति अतिव्याप्तिना पटेन पार्श्वगन्धपाशाङ्कुशवत् करयुग्मधृतेन शिरस्थेन निगूहति आच्छादयति आ ईषत् स्फुटाकारेण संपुटाकारेण युग्मेन अंतःकृत विश्वाच्छादन व्यापिना करद्वयेन उपलक्षिता। महापटावगुहिन्या, ये कृष्णा महापटावगुहिनी का ये अस्माभिः श्रीक्रमे या तिरस्करणी मन्यते सा एव उपगुहिनी शक्ति। अंकुशो भैरवाकारः पाशाङ्कुशधरो विभुः कपाल खड्वाङ्गधरो वसासिंहांसलम्पटः। भैरवाकार इति भ्रुकुटी कराल दमष्ट्रलवक्त्रः। अतएव नन्दिशिखायां नन्दिशिखा तंत्रात् अत्र प्रमाणं दीयते। एकवक्त्रो महाभीम इत्यादि स्निग्ध विद्रुमसन्निभाः पाशाङ्कुशाकारशिराः साध्यस्याकर्षणक्षमाः परः इति तत्रैव अविधानाद् एवं रूपः चिन्त्यः। उक्तवक्ष्यमाणस्य मन्त्रचक्रस्य आसनन्यासार्थम् आह नावं क्षीरार्णवं चोर्वी शक्तिमाधारिकां शुभाम्। आसनन्यासासनं किं? नावं, क्षीरार्णवं क्षीरसमुद्रम्, उर्वी पृथ्वी, शक्तिम् आधारशक्ति। आसनार्थं प्रयुञ्जीत शान्त्यर्थं सितनीरजम्। व्योमव्याप्त्या आधारशक्तिः, तदुपरि उर्वी पृथ्वी, तदूर्ध्वे आधारशक्ति, तदुपरि पृथ्वी, तदुपरि क्षीरार्णवः, तदुपरि प्लवनचलनधर्मतया तेजो वायु युद्धव्याप्त वायुद्वयव्याप्त्या नौः। नौका एतावती च शुद्धविद्या तत्व व्याप्तिक सिताब्जकन्दभूः। एतावता शुद्धविद्या तत्वपर्यन्तं व्याप्त कंद सिताब्जस्य श्वेतपद्मस्य कंदः। यथोक्तं श्रीपूर्वे आदावाधार शक्तिं तु नाभ्यदश्चतुरङ्गुलं धरां सुरोदं पोतं कंदश्चेति चतुष्टयम्। एवमासन मंत्रचक्रस्य ध्यानमुक्त्वा अत्रैव विशेषमाः सर्व एव तु देवी सुशुल्का शान्तिकारकाः रक्ता पीता सदा कृष्णा ध्यातव्या कर्मभेदतः। यत्र कर्मभेदतः रक्ता वश्यर्थं पीताः स्तंभनार्थं कृष्णा मारणार्थम इत्यादिवत्। रक्ता पीता तथा कृष्ण शुक्ला तु शान्तिकारकः शान्तिकारकः सुशुक्ला शान्तिकारकः पूर्वं प्रोक्तम्। वश्यादिवैचित्र्येण प्रागधिकारान्त एव यापि रक्षा विधिं माह अहान्यं संप्रवक्ष्यामि चक्रराजं महाबलं शान्त्यादौ अप्रतिहतम् आद्यन्त संपुटेनैव मध्ये नाम समालिखेत्। मंत्रजित इत्यस्य मृत्युजित मंत्रस्य आदौ इत्यनेन संपुटीकृत्य मध्ये साध्यस्य नाम लिखेत्। देवं दूती देवीश्च दूतीश्च पूर्ववद् विधिना न्यसेत्। मध्ये दलेषु विदलेषु अन्यतः सर्वतः सुधि गोरोचनादिभिः द्रव्येण लिखिताम् अवजकर्णिकां चंद्रमंडल मध्ये संपुटितं साध्यनाम लिखित्वा उपरि गायत्री सहितं देवं ध्यात्वा सितोपचारेण पूजयेत्। पूर्वादि दिक्पत्रेषु
जयादिदेवी चतुष्टय माग्नेयादि दिक्तलेषु जम्भन्यादिदूति जम्भन्यादिदूतीः मन्त्रसम्पुटिता नामतो लिखित्वा पद्मस्य बहिर्दिक्चतुष्टये किङ्करास्तद्बहिर्मायाङ्कुशो तद्बहिर्वज्रलाञ्छितचतुरस्र सन्निवेशं लिखित्वा सर्वमन्त्रचक्रं सितोपचारणार्चयेत् इति पिण्डार्थः। दूती चेद अकारात् किङ्करान् मायाङ्कुशद्वयं च अन्यत इति पद्मक्षेत्रात् बहिर्दिक्षु किङ्करादिन्यासः सर्वद इत्यनेन मायाङ्कुशयोर्बहिश्चतुष्कोणं चतुष्कोणं पुरं सूचितम्। एतच्च रक्षाचक्रम्। एतच्च रक्षाचक्रम्। यथानुरूप नैवेद्ये भूरिशान्तार्थमात्मना यथा यादृशं ध्यानं यादृशं च तत्र यादृशं च यादृशी च सिद्धिरवीक्षते तदनुरूपं नैवेद्यादि कर्तव्यम्। अन्यस्य वा प्रयुक्तव्यं लिखित्वा भ्यर्च बन्धनीयं लिखित्वा तस्य ये गुलिका इत्यादौ दत्वा और ग्रीवायां वामबाहो वा धारणीयम्। यष्टव्यं शान्तिकर्मणि बहिर्मण्डलकं कृत्वा अत्र औचित्येन होममाह। तिलतण्डुलमध्वाज्य क्षीरशर्करया सह होमयेत् पूर्वकुण्डे प्रशस्तेन्धनदीपिते। मन्त्रचक्र तृप्त्यर्थं पूर्ववदिति वर्तुल इत्यर्थः। सो वर्तुलाकारमण्डले महाशान्तिः प्रजायेत सत्यं मे नारदं वचः सर्वरक्षाविधानेषु याज्या दिव्यः सुसिद्धः प्रोक्तपदं क्रमेण बहिर्यागे क्रमान्तरेणापि इत्याह पंक्तिष्ठा वा यजेद्देवीर्मध्ये देवं च तुम्बुरं सर्वाश्रय समाप्नोति साधकः संयतेन्द्रियः। अंतर्यागे एवं यंत्रादो एवं लिख्यते बहिर्यागे यदि बहिर्यागः भवति यत् मण्डपादौ अंतर्यागः स्वगृहे भवति वेद्यां भवति बहिर्यागः मण्डपादौ यत् भवति तस्य क्रमान्तरेण पंक्तिर्वा यजेत् देवीं तत्र एकस्मिन् पंक्तौ वा सर्वानुपावेश्य यजेत् यद्वा मध्ये तुम्बुरु देवं तुम्बुरुनाथं संस्थाप्य तस्य परितः गायत्री सावित्री इत्यादि क्रमेण दिक्षु विदिक्षु तु यस्याः देव्याः यादृशं ध्यानं तादृशं संभावयित्या ध्यात्वा यजनं कुर्यात्। सर्वाः श्रियः एवं कुर्वतः किं भवति सर्वाः श्रियः समाप्नोति साधकः संयतेन्द्रियः। तो अस्य ध्याने एकाग्रचित्ता एव स्यात्। अन्यस्य वा प्रयुञ्जानो जयत्यत्र न संशयः। अत्र जगति जयति ईहिताप्त्या सर्वोत्कर्षेण वर्तत इति शिवं सर्वासिद्धिर्वमद्वाम स्रोतश्चक्रार्चनक्रमात् मृत्युजुज्जयति श्रीमन् नेत्रं शाक्तामृतोल्बणम्। सर्वासिद्धीनां वमनात् वामस्रोतचक्रस्य अर्चनक्रमेण मृत्युजित् भगवान् श्रीमत् मृत्युर्जित् जयति श्रीमत् नेत्रं शाक्तामृतोल्बणम्। शाक्तस्य अमृतस्य उल्बणं बन्धनकरः अवष्टम्भकः मृत्युजित् श्रीमन्नेत्रं जयति। ओम धवलराजत चंद्रमध्ये निषण्णं करधृतवरपाशं साभयं साङ्कुशं च अमृतवपुषं इन्दुक्षीरवर्णं त्रिनेत्रं प्रणमत सुरवन्द्यं मंशु संवादयन्तं सार्द्रं चन्द्रवग्न्यर्गनेत्रं स्वकरकलितमुद्रा वेदपाशाक्षमालां स्फटिकरजतमुक्तां गौतमीशं नमामि। नमो नारायण। प्रणमामि।